ओम श्री आदित्याय नमः। धियः सदा सवितृमंडल मध्यवर्ती नारायण सरसिजासन सन्निविष्टः केयूरवान् मकरकुंडलवान् किरीटिहारी हिरण्मय वपुः धृतशंख चक्रः। नमः सवित्रे जगदेक चक्षुषे जगत् प्रसूति स्थिति नाश हेतवे त्रैमयाय त्रिगुणात्मधारिणि विरंचि नारायण शंकरात्मनि नमः। नमोस्तु सूर्याय सहस्ररश्मै सहस्रशाखान्वित संभवात्मनि सहस्रयोगोद्भव भाव भागिनी सहस्र संख्या युगधारिणी नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्य दुःखक्षय कारणं च पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं देवगणैः सुपूजितम् विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं व्याधिविनाशदक्षं यद्रोगजुस्सामसु सम्प्रगीतम् प्रकाशितं येन च भूर्भुवस्व पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यज्योगिनो योगजुषां च सङ्घाः पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं सर्वजनैश्च पूजितम् योतिश्चकूर्यादिहमर्त्यलोकैम् यत्कालकालद्यमनादिरूपम् पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं विष्णु चातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं विश्वसृजं प्रसिद्ध मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्सङ्घरतेऽखिलं च पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं सर्वगतस्य विष्णु रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत् सवितृवरेण्यम्। यन्मण्डलं वेदविदोपगीतं यज्जोगिनां योगपथानुगम्यं तत्सर्वविद्यं प्रणमामि सूर्यं पुनातु मां तत् सवितृवरेण्यम्। सूर्यमण्डल सुस्तोत्रं जः पठेत् सततं नर सर्वपाप विशुद्धात्मा सूर्यलोके महीयते। इति श्री भविष्योत्तर पुराणि श्रीकृष्णार्जुन संवादे सूर्यमण्डल स्तोत्रं सम्पूर्णम्। हरिः ॐ।